श्रीमात्रे नमः श्रीगुरुभ्यो नमः सर्वदेवकृता कृता क्षमस्व क्षमस्वभगवत्यम्बा क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनाम् देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलं सर्वसम्पत्स्वरूपात्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवीत्वं सर्वयोषितः कैलासे पार्वतीत्वं च क्षीरोधे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीः देवदेवी सरस्वती गङ्गा चतुलसीत्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवीत्वं गोलोके राधिका स्वयं रासे रासे स्वरित्वं च बृन्दा बृन्दावने वने, वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने विरजा चम्पकवने शतश्रृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मीः राजगेहे गृहलक्ष्मीर्गृहे गुरुह गृहे इत्युक्त्वा देवता सर्वाः मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्कण्ठोष्टतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् य पठेत् प्रातरुद्धाय स वै सर्वं लभे ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसुतां सतीम् सुशीलां सुन्दरीं रम्याम् अतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभेते श्रियं हतबन्धुर्लभेद् बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभे ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वमोक्षसुहृत्पदम् इति सर्वदेव कृतलक्ष्मीस्तोत्रं सम्पूर्णम्